अथ श्री आदित्यहृदयस्तोत्रम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतेश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्य ब्रवीद्राममगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु वयं सनातनम् येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन आयुर्वर्धनमुत्तमं रश्मिरन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येषो तेजस्वी रश्मिभावनः ईश देवासुरगणान् लोकान् पाति गभस्तिभिः ईश ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वाहिनी प्रजाप्राणो ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चैः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्कण्डो सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजो सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथे प्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गला सर्वतापनः कविर्विश्वो महातेजा रक्ता सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हस्ये विश्वकर्मणे नमस्तमो विनिघ्नाय रुचये नाशयत्येष वै भूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः येषु सप्तेषु जागर्ते भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवास्य कृतवश्वेव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनमेव काग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततो गस्त्यो जगामशो यथा गतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रत्यतात्मवान् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतेश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्य ब्रवीद्राममगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु वयं सनातनम्
येन सर्वानरीन् वत्सो समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन आयुर्वर्धनमुत्तमं रश्मिरन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येषो तेजस्वी रश्मिभावनः ईश देवासुरगणान् लोकान् पाति गभस्तिभिः ईश ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्नि प्रजाप्राणो ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चे सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्कण्डो सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजो सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथे प्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गला सर्वतापनः कविर्विश्वो महातेजा रक्ता सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय शूराय आदित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोगनाय हिमगनाय शत्रुघ्नायामितात्मने कृतघ्नाघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हस्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये नाशयत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः येषु सप्तेषु जागर्ते भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवास्य कृतवश्वेव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावशीदति राघव पूजयश्वैनमेव काग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगामश यथा गतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रत्यतात्मवान् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतेश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्य ब्रवीद्राममगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु वैयं सनातनं येन सर्वानरीन् वत्सो समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन आयुर्वर्धनमुत्तमं रश्मिरन्तं समुद्यन्तं देवासुरनमस्कृतं
पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येषो तेजस्वी रश्मिभावनः ईश देवासुरगणान् लोकान् पाति गभस्तिभिः ईश ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वाहिनी प्रजा प्राणो ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चैः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्कण्डो सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजो सामपारगः घनवृष्टिरपां मित्रो विन्द्यवीथे प्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गला सर्वतापनः कविर्विश्वो महातेजा रक्ता सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हस्ये विश्वकर्मणे नमस्तमो विनिघ्नाय रुचये नाशयत्येष वै भूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः येषु सप्तेषु जागर्ते भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवास्य कृतवश्वेव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयश्वैनमेव काग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततो गस्त्यो जगामशो यथा गतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रत्यतात्मवान् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतेश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्य ब्रवीद्राममगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु वैयं सनातनम् येन सर्वा नरीन् वत्सो समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन आयुर्वर्धनमुत्तमं रश्मिरन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येषो तेजस्वी रश्मिभावनः ईश देवासुरगणान् लोकान् पाति गभस्तिभिः ईश ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः
महेन्द्रो धनदः कालो यमः सोमो यपां पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्नि प्रजाप्राणो ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगपूषा गभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चै सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्कण्डो सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजो सामपारगः घनवृष्टिरपां मित्रो विन्द्यवीथे प्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गला सर्वतापनः कविर्विश्वो महातेजा रक्ता सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हस्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये नाशयत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः येषु सप्तेषु जागर्ते भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवास्य कृतवश्वेव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावशीदति राघव पूजयश्वैनमेवाकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगामशो यथा गतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रत्यतात्मवान् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्य ब्रवीद्राममगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु वैयं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन आयुर्वर्धनमुत्तमं रश्मिरन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येषो तेजस्वी रश्मिभावनः ईश देवासुरगणान् लोकान् पाति गभस्तिभिः ईश ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपां पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्नि प्रजाप्राणो ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगपूषा गभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चै सप्तसप्तिर्मरीचिमान्
तिमिरोन्मथनः शम्भुस्त्वष्टा मार्कण्डोऽसुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजो सामपारगः घनवृष्टिरपां मित्रो विन्द्यवीथे प्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गला सर्वतापनः कविर्विश्वो महातेजा रक्ता सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघनाय हिमघनाय शत्रुघ्नायामितात्मने कृतघ्नाघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय पश्ये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये नाशयत्येष वै भूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः येषु सप्तेषु जागर्ते भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवास्य कृतवश्वेव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयश्वैनमेव काग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततो गस्त्यो जगामशो यथा गतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रत्यतात्मवान्।